गरं रम्यं गच्छमानो युधिष्ठिरः अस्तु वन्मनसा देवीं दुर्गां त्रिभुवनेश्वरीं यशोदा गर्भसम्भूतां नारायणवरप्रियां नन्दगोपकुले मङ्गलां कुलवर्धिनी कंसविद्रावणकरीम् अनुराणां क्षयङ्करीं शिलातटविनिक्षिप्ताम् आकाशं प्रतिगामिनी वासुदेवस्य भगिनीं दिव्यमाल्या विभूषितम् दिव्याम्बरधरां देवीं खड्गकेटकधारिणीं भारवतरणे पुण्ये ये स्मरन्ति सदा शिवां तान्वै तारयते पापा पङ्केगामि विदुर्बलां स्तोतुं प्रचक्रमे भूयो विविधैस्तोत्रसम्भवै आमन्त्र्यदर्शनाकाङ्क्षी राजा देवीं सहानुजः नमोऽस्तु वरदे कृष्णे ब्रह्मचारिणी बालार्कसदृशाकारे पूर्णचन्द्रनिभानने चतुर्भुजे चतुर्वक्त्रे पीनश्रोणिपयोधरे मयूरपिञ्चवलये केयूराङ्गदधारिणी भासिदेवी यधा पद्मनारायणपरिग्रहः स्वरूपं ब्रह्मचर्यञ्च विशिदं खेचरी कृष्णश्च विषमा कृष्णा सङ्कर्षणसमानना बिव्रती विपुलौ बाहु शक्रध्वजसमुच्रयौ पात्री च पङ्कजी घण्टी स्त्रीविशुद्धा च या भुवी पाशं धनुर्मः चक्रं विविधान्यायुधानि च कुण्डलाभ्यां सम्पूर्णाभ्यां कर्णाभ्यां च विभूषिता चन्द्रविस्पर्धिना देवी मुखेन त्वं विराजसे कुटेन विचित्रेण केशबन्धेन शोभिना भुजाङ्गो भोगवासेन श्रोणीसूत्रेण राजता भ्राजसे चावबद्धेन भोगेनेवेहमन्दरः द्वे जनसिकि पिञ्चाना मृच्छितेन विराजसे कौमारं व्रतमस्थाय त्रिदिवं पावितं त्वया तेन त्वं स्तूयसे देवी त्रिदशैः पूजसेऽपि च त्रैलोक्यरक्षणार्धाय महिषासुरनाशिनी प्रसन्नामे सुरज्येष्टे दयां शिवा भवा जया त्वां विजये चैव सङ्ग्रामे च जयप्रदा ममापि विजयं देहि वरदा त्वां च साम्प्रतं विन्ये चैव नगश्रेष्ठे तव स्थानं हि शाश्वतं काली काली महाकाली श्रीधूमांसपसुप्रिये कृपानुयात्रा भूतैष्यं वरदा कामचारिणी भारवतारे ये च त्वां संस्मरिष्यन्ति मानवा प्रणमन्ति च ये त्वां हि प्रभाते तु नराभुवि न तेषां दुर्लभं किञ्चित् पुत्रतो धनतोपि न दुर्गातारयसे दुर्गे तत्त्वां दुर्गास्रुता जनैः कातारे व्यवसन्नानाम् मग्नानां च महानवे दशुविर्वा निरुद्धानां त्वं गतिः परमानृणां जलप्रतरेणे चैव कान्तारेष्वटिवीषु च ये स्मरन्ति महादेवी न च सीदन्ति ते नराः त्वं कीर्तिश्रीर्धृति सिद्धिः सन्ध्या रात्रिः प्रभा निद्रा ज्योत्ना कान्तिश्चमादया नृणानाञ्च बन्धनमोहं पुत्रनाशं धनक्षयम् व्याधिं मृत्युं भयं चैव पूजिता नाशयिष्यसि सोऽहं राज्यत् परिभ्रष्टः शरणं त्वां प्रसन्नवान् प्रणतश्च युधा मूर्ध्ना तव देवि सुरेश्वरी ताहि मां पद्मपत्राक्षी सच्चे सच्या भवत्स्वना शरणं भव मे दुर्गे शरण्ये भक्तवत्सले एवं स्तुता हि सा देवी दर्शयामास पाण्डवम् उपगम्यतु राजाना मिदं वचनमब्रवीत् शृणराजान्महाबाहो मदीयं वचनं प्रभो भविष्यत्यचिरादेवा सङ्ग्रामे विजयस्तवा मम प्रसाद हत्वा कौरववाहिनीं राज्यं निष्कण्टकं कृत्वा भोक्षस्य मेदिनीं पुनः भातृभिः सहितो राजान् प्रीतिं प्राप्नसि कलाम् मत्प्रसादच्च ते सौख्या मारोग्यञ्च भविष्यति ये च सङ्कीर्तयिष्यन्ति लोके विगतकल्मषाः तेषां तुष्टा प्रदस्यामि राज्यमायुर्वपुस्सुतं प्रवासे नगरे चापि सङ्ग्रामे शत्रुसङ्कटी अतव्यां दुर्गकान्तारे गहाने जलदौ गिरौ ये स्मरिष्यन्ति मां राजन् यदाहं भवता स्मृता न तेषां दुर्लभं किञ्चित् दस्यन् लोके भविष्यति य इदं परमं स्तोत्रं शृणया द्वापे पठे तवा तस्य सर्वाणि कार्याणि सिद्धिं यास्यन्ति पाण्डवाः मत्प्रसादश्च वः सर्वान् विराटनगरे स्थितान् न प्रज्ञास्यन्ति कुर्वो नर वा तन्निवासिनः इति देवी युधिष्ठिरमरिन्दमम् रक्षां कृत्वा च पाण्डूनां तत्रैवान्तरधीयत रक्षां कृत्वा च पाण्डूनां तत्रैवान्तरधीयता तत्रैवान्तरधीयता विराटनगरं रम्यं गच्छमानो युधिष्ठिरः अस्तु वन्मनसा देवीं दुर्गां त्रिभुवनेश्वरीं यशोदागर्भसम्भूतां नारायणवरप्रियां नन्दगोपकुले जातं मङ्गलां कुलवर्धिनी कंसविद्रावणकरीम् अनुराणां क्षयङ्करीं शिलाततविनिक्षिप्ताम् आकाशं प्रतिगामिनी वासुदेवस्य भगिनीं दिव्यमाल्या दिव्याम्बरधरां देवीं खड्गकेटकधारिणीं भारवतरणे पुण्ये ये स्मरन्ति सदा शिवां तान्वै तारयते पापा पङ्केगामि विदुर्भलां स्तोतुं प्रचक्रमे भूयो विविधैस्तोत्रसम्भवै आमन्त्र्यदर्शनाकाङ्क्षी राजा देवीं सहानुजः नमोऽस्तु वरदे कृष्णे ब्रह्मचारिणी बालार्कसदृशाकारे पूर्णचन्द्रनिभानने चतुर्भुजे चतुर्वक्त्रे पीनश्रोणिपयोधरे मयूरपिञ्चवलये केयूराङ्गदधारिणी भासिदेवी यधा पद्मनारायणपरिग्रहः स्वरूपं ब्रह्मचर्यञ्च विशिदं खेचरी कृष्णश्च विषमा कृष्णा सङ्कर्षणसमानना बिभ्रती विपुलौ बाहु शक्रध्वजसमुच्चयौ पात्री च पङ्कजी घण्टी स्त्रीविशुद्धा च या भुवि पाशं धनुर्मः चक्रं विविधान्यायुधानि च कुण्डलाभ्यां सम्पूर्णाभ्यां कर्णाभ्यां च विभूषिता चन्द्रविस्पर्धिना देवी मुखेन त्वं विराजसे कुटेन विचित्रेण केशबन्धेन शोभिना भुजाङ्गो भोगवासेन श्रोणीसूत्रेण राजता भ्राजसे चावबद्धेन भोगेनेवेहमन्दरः द्वे जनसिखि पिञ्चाना मृच्छितेन विराजसे कौमारं व्रतमस्ताय त्रिदिवं पावितं त्वया तेन त्वं स्तूयसे देवी त्रिदशैः पूज्यसेऽपि च त्रैलोक्यरक्षणार्थाय महिषासुरनाशिनी प्रसन्ना मे सुरजेष्टे दयां कुरुसि वा भवा जया त्वां चैव सङ्ग्रामे च जयप्रदा ममापि विजयौ देहि वरदा त्वां च साम्प्रतं विन्ये चैव नगश्रेष्ठे तव स्थानं हि शाश्वतम् काली काली महाकाली श्रीधूमांसपशुप्रिये कृपानुयात्रा भूतैष्यं वरदाकामचारिणी भारवतारे ये च त्वां संस्मरिष्यन्ति मानवा प्रणमन्ति च ये त्वां हि प्रभाते तु नरा भुवि न तेषां दुर्लभं किञ्चित् पुत्रतो धनतोपि न दुर्गातारयसे दुर्गे तत्त्वां दुर्गास्रुता जनैः कातारे व्यवसन्नानां मग्नानां च महानवे दस्युभिर्वा निरुद्धानां त्वं गतिः परमानृणां जलप्रतरेणे चैव कान्तारेष्वटिवीषु च ये स्मरन्ति महादेवी न च सीदन्ति ते नराः त्वं कीर्तिश्रीर्धृति सिद्धिः सन्ध्यारात्रिः प्रभा निद्रा ज्योत्ना कान्तिश्चमादया नृणाना च बन्धनमोहं पुत्रनाशं धनक्षयम् व्याधिं मृत्युं भयं चैव पूजिता नाशयिष्यसि सोऽहं राज्यपरिभ्रष्टः शरणं त्वां प्रसन्नवान् प्रणतश्च युधा मूर्ध्ना तव देवि सुरेश्वरी ताहि मां पद्मपत्राक्षी सच्चे सच्या भवन्स्वना शरणं भव मे दुर्गे शरण्ये भक्तवत्सले एवं स्तुता हि सा देवी दर्शयामास पाण्डवम् उपगम्यतु राजाना मिदं वचनमब्रवीत् शृणराजान्महाबाहो मदीयं वचनं प्रभो भविष्यत्य चिरा देव सङ्ग्रामे विजयस्तवा मम प्रसाद हत्वा कौरववाहिनीम् राज्यं निष्कण्टकं कृत्वा मोक्षस्य मेदिनीं पुनः भातृभिः सहितो राजान् प्रीतिं प्राप्नसि कलाम् मत्प्रसादच्चते सौख्या मारोग्यं च भविष्यति ये च सङ्कीर्तयिष्यन्ति लोके विगतकल्मषाः तेषां तुष्टा प्रदर्श्यामि राज्यमायुर्वपुस्सुतं प्रवासे नगरे चापि सङ्ग्रामे शत्रुसङ्कटे अतव्यां दुर्गकान्तारे गहाने जलदौ गिरौ ये स्मरिष्यन्ति मां राजन् यदाहं भवता स्मृता न तेषां दुर्लभं किञ्चि दस्यन् लोके भविष्यति य इदं परमं स्तोत्रं शृणया द्वापे पठेतवा तस्य सर्वाणि कार्याणि सिद्धिं यास्यन्ति पाण्डवाः मत्प्रसादश्च वः सर्वान् विराटनगरे स्थितान् न प्रज्ञास्यन्ति कुर्वो नर वा तन्निवासिनः इति ज्ञा वरदेवि दे युधिष्ठिरमरिन्दमम् रक्षां कृत्वा च पाण्डूनां तत्रैवान्तरधीयत रक्षां कृत्वा च पाण्डूनां तत्रैवान्तरधीयता तत्रैवान्तरधीयता